सिर्फ डीडी न्यूज पर। अभिवादे अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। पोलैंड देशप्रवासरतस्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः अद्य वार्सा इत्यत्र भवेत् औपचारिकं स्वागतम्। स्वीयसमकक्षं डोनाल्ड टस्क अथ राष्ट्रपतिम् आन्द्रेज डूडा इत्येतं सम्मिल्य सम्भाषेत प्रधानमन्त्री मोदी। अज्ञातसैनिकस्मारके दद्यात् श्रद्धाञ्जलिम्। उद्योगजगतः नेतॄन् अपि सम्मिलेत् असौ। पोलैंड प्रवासस्य प्रथमे दिने भारतीय समुदायम् अमिलत् प्रधानमन्त्री मोदी। विश्वाय श्रावितवान् शान्ति सन्देशम्। असौ उक्तवान् भारतं शान्तेः प्रतीकभूतमस्ति। समयः एषः युद्धस्य नास्ति। कोल्हापुर स्मारकमपि गतवान् प्रधानमन्त्री। कोलकाता नगरे जाते बलात्कार हत्या प्रकरणे अद्य शीर्षन्यायालये भवेत् वादश्रवणम्। केन्द्रीयान्वेषणविभागः समर्पयेत् प्रतिवेदनम्। तत्रैव न्यायाकाङ्क्षिणः चिकित्सकानां विरोधप्रदर्शनं प्रवर्तमानम्। रोगिणां स्थितिः न भद्रायते। दिल्ल्याः मद्यनीतिगते प्रवञ्चनायाम् आरोपिण्याः केकवितायाः प्रकरणे प्रवर्तननिदेशालयः अद्य शीर्षन्यायालये समर्पयेत् उत्तरम्। आंशिकमुक्तिप्रदायिकायाः याचिकायाः निराकृतिमालक्ष्य कृतमस्ति समाह्वानम्। आन्ध्रप्रदेशस्य अनकापल्ली इत्यत्र रसायनोत्पादनकेन्द्रे जातेन विस्फोटेन एतावता 17 जनाः मृताः, 10 जनाः व्रणिताः। मुख्यमंत्री चंद्रबाबू नायडू तत्र अन्वेषणार्थम् आदेशं प्रकटितवान्। आगामिने 37 होरावधौ असम, मेघालय, त्रिपुरा, केरल, लक्षद्वीपेषु प्रचण्डवृष्टिपातस्य संभावना। तावत् आगामिनं 7 दिनं यावत् मध्यप्रदेश, कोङ्कण, गोवा, गुजरात क्षेत्रेषु अपि महावृष्टेः सञ्चेतना प्रकाशितं गता। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी पोलैंड देशस्य प्रवासे अस्ति। प्रधानमन्त्री एतस्मिन् यात्राक्रमे पोलैंड देशस्य प्रधानमन्त्रिणं राष्ट्रपतिं च सम्मिलेत्। 45 वर्षाणाम् अनन्तरं तावत् कस्यापि भारतीयप्रधानमन्त्रिणः एषा प्रथमा पोलैंड देशीया यात्रा अस्ति। इतः पूर्वं 1979 वर्षे मोरारजी देसाईवर्यः प्रधानमन्त्रीरूपेण पोलैंड देशं गतवान् आसीत्। प्रवासस्य प्रथमे दिने प्रधानमन्त्री वार्सा इत्यत्र जाम साहब नवानगर स्मारकं गतवान्। एतत् स्मारकं पोलैंड प्रशासनेन गुजरातस्य जाम साहब दिग्विजय सिंह जी, रणजीत सिंह जी इत्येतेषां सम्मानने निर्मितमस्ति। सहैव प्रधानमन्त्री वार्सास्थिते मोन्टी कैसिनो स्मारकमपि गतवान्। तावत् पोलैंड प्राप्तेः अनन्तरं प्रधानमन्त्रिणः औपचारिकं स्वागतम् अद्य भवेत्। तत्रैव पोलैंड देशे प्रधानमन्त्री नरेन्द्र मोदी प्रवासी भारतीयान् समबोधयत्। प्रधानमन्त्री नरेन्द्र मोदी भारतं स्थायीरूपेण शान्तेः प्रतीकभूतं संसूचितवान्। असौ उक्तवान् यत् भारतस्य एतत् स्पष्टमतमस्ति, एषः युद्धस्य समयः नास्ति इति। एतस्मिन् क्रमे प्रधानमन्त्री उक्तवान् यत् विश्वं शीघ्रमेव भारतस्य उत्कर्षं द्रक्ष्यति। भारतम् अवलम्ब्य विश्वस्मिन् उत्तमं वातावरणमस्ति। आने वाले वर्षों में दुनिया भारत का जबरदस्त आर्थिक उभार देखने जा रही है। नेस्कॉम का अनुमान है कि अपने डिजिटल इंफ्रास्ट्रक्चर के कारण भारत इस दशक के अंत तक $1 ट्रिलियन की इकोनॉमी बन जाएगा। आज भारत सेमीकंडक्टर मिशन, डीप ओशन मिशन, नेशनल ग्रीन हाइड्रोजन मिशन, नेशनल क्वांटम मिशन और एआई मिशन पर इसलिए काम कर रहा है
ताकि आने वाले अनेक दशकों तक भारत बहुत आगे रहे। भारत आने वाले कुछ वर्षों में अपना स्पेस स्टेशन स्थापित करने की भी तैयारी कर रहा है और वो दिन दूर नहीं जब आप भारत के एस्ट्रोनॉट्स को मेड इन इंडिया गगनयान से अंतरिक्ष में जाते हुए देखेंगे। आन्ध्रप्रदेशस्य अनकापल्ली इत्यत्र एकस्मिन् फार्मा इति रसायननिर्माणशालायां सञ्जातेन विस्फोटकारणेन 17 जनाः मृताः, प्रायः 10 जनाः तत्र व्रणिताः जाताः। प्रधानमन्त्री नरेन्द्र मोदी घटनाम् अनुशोचितवान्, अथ दुर्घटनायां मृतकान् परिवारान् प्रति स्वीयां संवेदनां प्रकटितवान्। व्रणितानां च शीघ्रस्वास्थ्यलाभार्थं कामनाम् अपि कृतवान्। ध्येयं यत् मृतकानां परिजनेभ्यः प्रधानमन्त्री राष्ट्रियसाहाय्यकोषतः 2 लक्षरूप्यकाणाम् अनुग्रहराशिप्रदानाय अथ व्रणितेभ्यः 50,000 रूप्यकात्मकराशिप्रदानाय घोषणा अपि कृता अस्ति। कोलकाता नगरे आर्जीकर इति चिकित्साविद्यालये अथ चिकित्सालये दुष्कर्महत्या विरोधे चिकित्सकानां प्रदर्शनं तत्र प्रवर्तमानमस्ति। तावत् तस्मिन् प्रकरणे शीर्षन्यायालये अद्य वादश्रवणं भवेत्। गते वादश्रवणे शीर्षन्यायालयस्य निर्देशानुसारं केन्द्रीयान्वेषणाभिकरणेन अद्य प्रकरणेन सम्बद्धं स्थितिपरं प्रतिवेदनं प्रस्तुतं करिष्यते। तावत् कोलकाता दुष्कर्म प्रकरणमालक्ष्य सम्पूर्णेऽपि देशे चिकित्सकाः कार्यपिधानम् अथ प्रदर्शनं समाचरन्तः सन्ति। तावत् चिकित्सकैः आचर्यमाणेन पिधानकारणेन दिल्लीस्थिते एम्स इति चिकित्सालये रोगिणां स्थितिः चिन्ताकुला अस्ति। विशेषतः अन्यराज्येभ्यः आगताः रोगिणः तत्र महत्काठिन्यम् अनुभवन्तः सन्ति। मदिरा नीतिगते भ्रष्टाचारप्रकरणे बीआरएस इति दलस्य नेत्र्याः के कविता इत्येतस्याः कारागृहात् मुक्तियाचिकामालक्ष्य प्रवर्तननिदेशालयः अद्य स्वीयं प्रत्युत्तरं शीर्षन्यायालये प्रस्तुतं कुर्यात्। ध्येयं यत् के कविता इत्येतस्याः मुक्तियाचना प्रकरणस्य निराकरणमुद्दिश्य शीर्षन्यायालयेन ऑगस्ट मासस्य 12 दिनाङ्के प्रवर्तननिदेशालयस्य केन्द्रीयान्वेषणाभिकरणस्य च प्रत्युत्तरम् अभियाचितमासीत्। राष्ट्रपति पदासीना द्रौपदी मुर्मु फरीदाबाद स्थलस्य जेसी बोस विज्ञान प्रौद्योगिकी विश्वविद्यालये आयोजिते 5मे दीक्षांत समारोहे सम्मिलिता अभवत्। अत्रान्तरे हरियाणा राज्यस्य राज्यपालः बण्डारू दत्तात्रेयः अपि उपस्थितः आसीत्। कार्यक्रमे 37,500 विद्यार्थिनः शोधप्रमाणपत्राणि स्वीकृतवन्तः। एतदतिरिच्य समारोहे प्रतिभाशालिभ्यः छात्रेभ्यः स्वर्णपदकानि अपि प्रदत्तं गतानि। कार्यक्रमे उद्बोधनक्रमे राष्ट्रपतिना कथितं यत् उच्चशिक्षाक्षेत्रे बालिकाः सततम् अग्रत्वं भजन्ते इति सुखास्पदम् अस्ति। राष्ट्रपतिना एतदपि कथितं यत् युवानः भारतस्य विकासध्वजवाहकाः भूत्वा देशस्य विकासे महत्वपूर्णां भूमिकां निभालयन्तः सन्ति। दीक्षांत समारोह का दिन हर विद्यार्थी के जीवन का अत्यंत महत्वपूर्ण अवसर होता है। इस दिन आपको आपके कई वर्षों का परिश्रम का फल प्राप्त होता है और आप अपने करियर के नए चरण में प्रवेश करते हैं। आज पीएचडी की उपाधि प्राप्त करने वाले 13 शोधार्थियों में 8 छात्राएं हैं। ये वर्ष की बात है कि उच्च शिक्षा और शोध के क्षेत्र में हमारी बेटियां आगे बढ़ रही हैं। उपराष्ट्रपतिः जगदीप धनखडवर्यः गुजरात राज्यस्य अहमदाबाद गान्धीनगरयोः यात्रां करिष्यति। स्वीये एकदिवसीये प्रवासक्रमे उपराष्ट्रपतिः गान्धीनगरे राष्ट्रिय फॉरेंसिक विज्ञान विश्वविद्यालये छात्रान् संकाय सदस्यान् च सम्बोधयिष्यति। सममेव धनखडवर्यः अहमदाबादस्थिते गुजरात विश्वविद्यालये आयोजयिष्यमाणे अन्ताराष्ट्रीय सम्मेलने मुख्यातिथित्वमपि निभालयिष्यति।
नवदिल्ली स्थिते विज्ञानभवने पञ्चषष्ट्यधिकैकशततमस्य आयकरदिवसस्य आयोजनम् अभवत्। एतस्मिन् अवसरे केन्द्रीयवित्तमन्त्रिपदासीना निर्मला सीतारामणः, वित्तराज्यमन्त्री पङ्कजचौधरी च उपस्थितौ आस्ताम्। तत्र आयकरविभागे उत्तमकार्यकरणाय कतिपयाः पुरस्काराः अपि कर्मिभ्यः प्रदत्तं गताः। केन्द्रीयवित्तमन्त्रिपदासीनया उक्तं यत् अधुना करसङ्कलनप्रक्रियायां प्रत्यक्षं कस्यापि उपस्थितिः नास्ति, अतः करदातॄणां विश्वासः विभागे अभिवृद्धः अस्ति। अनेन करसङ्कलनप्रक्रियायां या हि सरलता आगता, तया करसङ्कलने वृद्धिः जाता। देशस्य च विकासगतिः एतद्द्वारा तीव्रीभूता अस्ति। केन्द्रीयवित्तमन्त्रिपदासीनया उक्तं यत् अधुना करसङ्कलनप्रक्रियायां वृद्धिः जायमाना अस्ति। भारतीय जनता पार्टी दलस्य राष्ट्रीय अध्यक्षः तथा केन्द्रीय मंत्री जेपी नड्डा भाजपा को जानो इत्येतस्य उपक्रमस्य अन्तर्गतं मलेशिया देशस्य प्रधानमन्त्रिणं दातो सेरी अनवर बिन इब्राहिम इत्यमुं मिलितवान्। मन्त्रणावधौ नेतृद्वयेन अपि गते दशके भारत-मलेशिया देशयोः मध्ये द्विपक्षीयसम्बन्धेषु सञ्जाताम् उल्लेखनीयप्रगतिमालक्ष्य चर्चा कृता। नवदेहली स्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य अथ तिरुपति स्थितस्य राष्ट्रीय संस्कृत विश्वविद्यालयस्य संयुक्त तत्त्वावधाने आयोज्यमानस्य उत्कर्ष महोत्सवस्य शुभारम्भः अद्य प्रभृति भवेत्। ऐषमः द्विदिनात्मकः एषः महोत्सवः नवदिल्ल्याम् अद्य प्रभृति आरभेत। एतस्मिन् क्रमे दिल्ली स्थितस्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यालयस्य कुलपतिः आमन्त्रणं कृत्वा सन्देशमेतत् प्रसारितवान्। संस्कृतस्य माध्यमेन विकसित भारतस्य यः स्वप्नो दृष्टः वर्तते अस्माकं प्रधानमन्त्रिणा श्री नरेन्द्र मोदी महाभागेन, तस्य स्वप्नस्य साकारता कथं भवितुमर्हति, तस्याः साकारतायां संस्कृत विश्वविद्यालयानां किं महत्त्वम् अस्ति, का भूमिका भवितुमर्हति। अतः अस्माभिः देशे प्रायः 15 संस्कृत विश्वविद्यालयाः राज्यस्तरीयाः राज्यसम्पोषिताः सन्ति, विविध राज्यैः सम्पोषिताः सन्ति। तेषां सर्वेपि कुलपतयः अस्माभिः आहूताः। मन्ये 12 संख्याकाः 13 संख्याकाः वा कुलपतयः कार्यक्रमेऽस्मिन् भागं ग्रहीष्यन्ति। तेषां समेषामेव मतान्याधृत्य वयं विचारिष्यामः यत् अस्माकं राष्ट्रस्य उन्नतिः कथं स्यात्। कार्यक्रमानन्तरम् अस्माकम् एका काचन कार्ययोजनापि निर्मिता भविष्यति, याम् आश्रित्य वयं भविष्ये कार्यं कर्तुम् उद्यताः भवेम। अयम् उत्कर्ष महोत्सवः सर्वान् आह्वयति। एतन्माध्यमेन वयं सर्वानेव संस्कृतप्रेमिणो जनान् आह्वयामः। ते आगत्य स्वकीयां भूमिकां गृहीत्वा संस्कृतस्य विकासार्थं कार्यं कुर्युः। जम्मूकाश्मीरे चिनार पुस्तकमहोत्सवस्य आयोजनं क्रियमाणमस्ति। ऑगस्ट मासस्य 17 दिनाङ्कतः 25 दिनाङ्कं यावत् जम्मूकाश्मीरस्य श्रीनगरस्य SKICC इत्यत्र प्रवर्तमाने नवदिवसीये चिनार पुस्तकमहोत्सवे देशस्य प्रसिद्धाः चलच्चित्रकाराः, पत्रकाराः, कलाकाराः च तत्र सहभागितां कुर्वन्तः सन्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्। मन की बात है जन जन की।